திருச்சிற்றம்பலம். நம பார்வதிபதையே ஹர ஹர மகாதேவா. தென்னாடுடைய சிவனே போற்றி, எந்நாட்டவர்க்கும் இறைவா போற்றி போற்றி. ஸ்ரீஹாலாஷ்ய மாகாத்மியம் 26வது அத்தியாயம். இந்த அத்தியாயத்தில் சிவன் சித்தராக அருள் புரிந்ததை பற்றி பார்க்க போகிறோம். षड्विंशोऽध्यायः. अगस्त्यः वक्ष्ये यष्मागमाश्चर्यं हालास्येषकृतं द्विजाः चित्रं सिद्धचरित्रं तच्छृणुत्वं मुनिपुङ्गवः. हालास्ये वासिदेवस्तु कनकाचलकार्मुकः कर्तुं लीलाविचित्राश्च समर्थो भक्तवत्सलः. विश्वकर्मा विनिष्पन्न विमानवाससुप्रियः महतैश्वर्यदानार्थं मधुरापुरवासिनां तस्याभिषेकपाण्ड्यस्य महाभक्तियुधस्य च दातुं सर्वार्थसिद्धिश्च सिद्धवेषं समग्रहीतो कटकाभ्यां नूपुराभ्याम् अलङ्कृतपदद्वयम् आच्छादनं च कौपीनं धृत्वा शार्दूलचर्मणा कत्वाङ्गविलसत्पाणिर्भस्मोद्धूलितविग्रहः भस्मधाराभिरामांसो महामेरुसमुन्नतः सर्पसन्नद्धकपिल ह्रस्वकुञ्चितसज्जटः अद्यन्तसुन्दरस्फटिककुण्डलाभ्यां मनोहरः मन्दस्मितलसद्वक्त्रः कुन्दकुट्मलदन्तवान् शुभ्राभिरस्तिमालाभिरावेष्ट्य च कलेभरम् विचित्रोद्यानबन्धेन कटिशोभां विधाय च षोडशाब्दाकृतिः सौम्यो योगपट्टं समुद्वहन् वेत्रं च काञ्चनमयं धृत्वा दक्षिणपाणिनाः सिद्धसन्मथुरावीथ्यां चरति स्म मुदान्वितः. ये ये जनाः समाहूयं तं सिद्धं परिपूज्य च प्रार्थयन्ति च यद्वस्तु तेभ्यस्तेभ्यो ददाति ततो. केचिद्वृद्धास्तदागत्य जर्जरीकृतविग्रहाः निर्दन्ताकाशकेशकेशा च प्रार्थयन्ति स्म यौवनं दिव्यया वेत्रयष्ट्या च तेषामूर्धसु सम्पृशन् युवत्वं प्रददौ तेभ्यो महासिद्धो महेश्वरः. वन्द्या काचित् समायाता श्रुत्वा सिद्धस्य वैभवं तासां पाले पश्म दत्त्वा गर्भिणीस्ताशकारस अन्दाशपतिराशान्ये समाजग्मुस्सम्प्रमं तेभ्यः शाञ्जनतानेन तद्दोषं हरति स्म सः. पङ्गवपाणिहीनाश्च कुब्जाश्चान्ये समाययुः भस्मवेत्रप्रहाराभ्यां रक्षयामास तान् मुदा. भूतपिशाचाद्यैः पीडिता बहवो जनाः आगत्य दृष्ट्वा तं सिद्धं विमुक्ता विविधापदः कुष्ठमष्टादशविधं परिहृत्य च भस्मना कुष्ठव्याधियुतानां च करोति स्म महत्प्रियं. शिरकर्णाक्षिरोगार्ता ज्वरगुल्मादिपीडिताः सर्वे निरोगतां प्रापुस्तश्चिद्दस्य कटाक्षतः. दारिद्र्यकर्षितानां च जनानां भवनानि च धनधान्यसमृद्धानि सिद्धेशेन कृतानि च वैश्यवादवयस्तम्भान् ऋष्याकर्षणाञ्जनम् एवं वकारात्रितयम् अकारत्रितयं तथा यूनां च दर्शयित्वा तान् मोहयामास सन्ततम्. इन्द्रजालमहाजालप्रमुखानि महान्ति च विचित्राणि च कर्माणि दर्शयामास वै मुहुः. वैश्याकर्षणविद्वेषस्तम्भनोच्चाटनादिभिः
वशीकृता जनाः सर्वे शम्भुना सिद्धरूपिणा अश्वांशरासभागारन् अश्वाकारांशरासभान् बीटालांश महाव्याघ्रान् पुनर्व्याघ्रान् बिडालकान् वृद्धांश बालरूपेण बालान् वृद्धस्वरूपतः एवं बहुविधं कर्म कृत्वा विहरति स्म सः पुरोपवनमासाद्य तत्र छिद्राण्यदर्शयन् लाङ्गलीवृक्षुवृदानि तालावृक्षान् करोति च ताळांशलाङ्गलिवृक्षान् पुनरप्येकरोत् प्रभुः एवं वृक्षविपर्यासं कृत्वा अनेकप्रकारदः अपुष्पितान् पुष्पितांश सफलानफलानपि उन्नतानपि नीचांश प्रस्वानत्युन्नतानपि ऊगपुण्णागपणसहसकार दिपादपान् इति कृत्वा वेगवतीं निर्जलां सजलां व्यदात् भूयश्च निर्जलां कृत्वा क्रीडयामास तैर्जनैः दूरस्थं पर्वतमपि समीपस्थमिवाकरोत् समीपस्थं पर्वतं च दूरस्थितमिवाकरोत् रात्रिसिह्नानि सर्वाणि दिवाकाले अभ्यदर्शयत् दिवासिह्नानि रात्रौ च दर्शयामास स प्रभुः कत्वाङ्गमम्बरे स्थाप्य तस्मिन् शुचिं निधाय च पादाङ्कुष्ठक्रदस्तायां स्थित्वा प्रमणमादनोत् पुनस्तस्यां शिरस्ताभ्य पादवूर्ध्वं प्रसार्य च वेगात् चकार प्रमणं सिद्धो विस्मापयन् जनान् पुनः सिद्धकेचरसन् सचारविककेन्द्रवत् अथ मेघपथं गत्वा कालमेघसुगर्जितम् आकृष्य भुजदण्डाभ्यां वेगात् प्राप्य महीतलं दर्शयित्वा जनानां तं विद्युन्माला विभूषितं पश्यान् मुमोच तं मेघं सोऽपि स्वपदं मायया अन्यांश केचरान् सर्वान् पलादाकृष्य भूतले पुनर्मुञ्चति तान् सर्वान् भीत्या धावन्ति ते द्रुतं दिव्याञ्जनप्रदानेन भूकतानि बहूनि च अनर्करत्नगणक कलदौतमुखानि च विविधानि च वस्तूनि सिद्धो व्यक्तिचकार च अग्निस्तम्भ जलस्तम्भ वायुस्तम्भमुखाक्रियाः चतुष्षष्टिकलाशान्याः सर्वा विद्या प्रदर्शिताः अपेक्षितानि वस्तूनि भोगमोक्षपरायणैः यानि तानि च सर्वाणि सिद्धो अयत्नात् ददौ प्रभुः वेदशास्त्रपुराणादि विद्या सर्वा सलक्षणाः वसन्तु जिह्वा स्वस्मागमिति ववृष्य केचन तेषां द्विजानां जिह्वासु भस्मानुक्षेपमात्रतः सर्वविद्यासमभवन् विचित्रं किमतः परं ये वृद्धा यौवनं प्राप्तस्तेषां पत्न्यास समाययोः ददौ च तासां तारुण्यं रूपलावण्यसंयुतम् अन्तर्वद्यन् समभवन् पुनस्तासिद्धवैभवात् एवमन्यान्यनेकानि दर्शितान्यद्भुतानि च कशक्तस्तानि सर्वाणि वक्तुं वागीश्वरं विना सम्पश्यतां जनानां तु परमानन्ददानि च एवं विचित्रकर्माणि कृत्वा सञ्चरति स्म सः स्थूल कदाचित् क्षीणश्च क्षणं दीर्घोत वामनः अदृश्यश्च क्षणं तृष्यस्तेजस्वी मायया वृतः जनैरपूर्ववस्तूनि तपोभिर्दुर्लभानि च प्रार्थितानि च सर्वाणि प्रददौ स कृपानिधिः सर्वसिद्धिप्रदं सिद्धं सर्वसद्गुणसंयुतम् शान्तं कारुण्यसपूर्णं जना दृष्ट्वा अधिविस्मिताः आश्चर्याण्येवमालोक्य वर्तन्ते स्मस्य पार्श्वतः राज्याभिषेकपाण्ड्योऽपि श्रुत्वा सिद्धस्य वैभवं
स्वजनान् प्रेषयामास काञ्चित् कर्मकरान् शुशोन् येन केन प्रकारेण सिद्धं दर्शयतेति मे उद्युञ्जते ग्रहीतुं तं जनता सा तु तद्वसा तत्कृतानि विचित्राणि विलोक्यादीव विस्मिता शरति स्म मुदा युक्ता तस्य सिद्धस्य पृष्ठतः इति सिद्धस्य चरितं शृणोति पठति यः तस्य सर्वाणि सौख्यानि वर्धन्ते सर्वसम्पदः एवं विंशातु लीलेयं सुन्दरेश महेशितुः श्रुता वा पठिता वापि सर्वसौख्यप्रदायिनी। इति श्रीस्कान्दे महापुराणे अगस्त्यसंहितायां हालास्यमाहात्म्ये सिद्धचरित्रं नाम षड्विंशोऽध्यायः। नमः पार्वतीपतये हर हर महादेवा। தென்னாடுடைய சிவனே போற்றி, எந்நாட்டவர்க்கும் இறைவா போற்றி போற்றி. ஓம் நம சிவாய. திருச்சிற்றம்பலம்.